శ్రీ యంత్రోద్ధారక హనుమత్ స్తోత్రం. నమామి దూతం రామస్య సుఖదం చ సురద్రుమం శ్రీమారుతాత్మ సంభూతం విద్యుత్కాంచన సన్నిభం పీనవృత్తం మహాబాహుం సర్వశత్రు నివారణం రామప్రియతమం దేవం భక్తాభీష్టప్రదాయకం నానారత్న సమాయుక్తం కుండలాది విరాజితం దాత్రిం షల్లక్షణోపేతం స్వర్ణపీఠ విరాజితం त्रिशत्कोटिबीज संयुक्तं द्वादशार्वति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ ह्यदिस्तौ सुकृताञ्जलिं हंसमत्र प्रवत्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मर्तमञ्जकं सर्वादाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूतपं किङ्काराः सर्ववेद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः द्रुपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं कान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री व्यासराजकृत यन्त्रोद्धारक हनुमत् स्तोत्रम्।